मेरे चैनल पर आप सभी का फिर से स्वागत है। आज बुधवार है और बुधवार का दिन गणेश जी को अति प्रिय है। बुधवार के दिन यदि कोई गणेश जी का विधिवत पूजा या जाप या स्मरण करता है तो गणेश जी उनकी सभी इच्छाएं पूर्ण करते हैं। अगर आपके घर में धन की कमी चल रही है, कर्जों से आप घिरे हुए हो और आपके घर में बीमारी आपका पीछा नहीं छोड़ रही, तो आपको बस गणेश जी के इस मंत्र का 108 बार जाप या स्मरण करना है। आप स्वयं देखेंगे कि कुछ ही दिनों में आपके घर से बीमारी छू मंतर हो जाएगी, आपके घर में धन की वर्षा होगी और आपके सारे कर्ज खत्म हो जाएंगे। आपको बस विधिवत गणेश जी के इस मंत्र का जाप करना है। चलिए जानते हैं मंत्र। उससे पहले अगर आपने वीडियो को अभी तक लाइक नहीं किया तो पहले लाइक करें और चैनल को जल्दी से जल्दी सब्सक्राइब करें ताकि आप गणेश जी के इस मंत्र को हर रोज सुन सके। मंत्र: एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदंताय शुद्धाय सुमुखाय नमो नमः। प्रपन्न जनपालाय प्रणतार्ति विनाशिने। एकदन्ताय शुद्धाय सुमुखाय नमो नमः। प्रपन्नजनपालाय प्रणतार्तिविनाशिने। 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 एकदन्ताय शुद्धाय सुमुखाय नमो नमः। प्रपन्नजनपालाय प्रणतार्तिविनाशिने।